ओम अहमित्यष्टर्जस्य सूक्तस्य वागाम्भृणी ऋषिः सच्चित्सुखात्मकः सर्वगतः परमात्मा देवता द्वितीयाया ऋचो जगति शिष्टानां त्रिष्टुप्छन्दः देवी माहात्म्यपाठे विनियोगः। ओम अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणो भा बिभर्म्यहमिन्द्राग्नी अहमश्विनोभा अहं सोममाहनसं बिभर्म्यहं त्वष्टारमुतपूषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्री संगमनी वसूनां चिकितुषी प्रथमा यज्ञियानां तां मा देवा व्यदधुः पुरुत्रा भूरिस्थात्रां भूर्या वेशयन्तीं मयासो अन्नमत्तियो विपश्यति यः प्राणिति य ईं शृणोत्युक्तम् अमन्तवो मान्त उपक्षियन्ति श्रुधिश्रुतश्रद्धिवन्ते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतमानुषेभिः यं कामयेतन्तमुग्रं गृणोमि तं ब्रह्माणन्तमृषिन्तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे शरवे हन्तवा उ अहञ्जनाय समदं गृणोम्यहं द्यावा पृथिवी आविवेश अहं सुवे पितरमस्य मूर्धन्ममयो निरप्स्वा अन्तः समुद्रे ततो वितिष्ठे भुवनानुविश्वोतामून्द्यां वर्ष्मणोपस्पृशामि अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा पर एना पृथिव्यै तावती महिना सम्बभूव। ओम।